विशाचमतये नमो नमो वृषेभ्यो वरिणेभ्यः मधूनां पतये नमो नमः अग्निराय धीमहि मधीनां पतये नमो नमो हरिकेशायोपवेशिने पुष्टानां पतये नमो नमो पुरुषाय व्याधिरेणानां पतये नमो नमो भक्तेत्ते जगदां पतये नमो नमो रोहिताय समदे सुद्राय चित्राणां पतये नमो नमः सूताय हस्ते फलानां पतये नमो नमो रोहिताय विषाणां पतये नमो नमो भुवन्तये वायुसिताय उदरीणां पतये नमो नमो मन्त्रणे वाणिजाय विषाणां पतये नमो नमः उच्चे घोषाय ग्रन्थे देवतीनां पतये नमो नमः कृष्णाय दया भावदे शिवानां पतये नमो नमः सामानाय नित्याधिर आध्यात्मीनां पतये नमो नमो निगमिते नकुबायते नानां पतये नमो नमो निवेरते परिचराय अरण्यानां पतये नमो नमो भञ्जते परिमते स्थायुनां पतये नमो नमो कुलिमते पुष्कराण पतये नमो नमः श्रीगाय भोजितागुसभयमुषणां पतये नमो नमो सुनिर्भवतञ्जर्भवसिद्धानां पतये नमो नमो उष्णिगिरे गिरिजराय गुरुज्जानां पतये नमो नमः धर्माय नमो नमः आनन्दानेभ्यः प्रतिदानेभ्यः नमो नमः आयविरोधभ्यः नमो नमो श्रीभ्यो नमो नमः सुरजोदाग्रभ्यः नमो नमः सयानेभ्यः आसीनेभ्यः नमो नमः चित्रबोधाभ्यः नमो नमः सभाभ्यः सभापतिभ्यः नमो नमो श्रीभ्यो समभ्यः नमो नमः आप्याधिभ्यो प्रियन्तेभ्यः नमो नमः नमो नमो वृषेभ्यो वरिणेभ्यः मधूनां पतये नमो नमः अग्निराय धीमहि मधीनां पतये नमो नमो हरिकेशायोपवेशिने पुष्टानां पतये नमो नमो पुरुषाय व्याधिरेणानां पतये नमो नमो भक्तेत्ते जगदां पतये नमो नमो रोहिताय समदे सुद्राय चित्राणां पतये नमो नमः सूताय हस्ते फलानां पतये नमो नमो रोहिताय विषाणां पतये नमो नमो भुवन्तये वायुसिताय उदरीणां पतये नमो नमो मन्त्रणे वाणिजाय विषाणां पतये नमो नमः उच्चे घोषाय ग्रन्थे देवतीनां पतये नमो नमः कृष्णाय दया भावदे शिवानां पतये नमो नमः सामानाय नित्याधिर आध्यात्मीनां पतये नमो नमो निगमिते नकुबायते नानां पतये नमो नमो निवेरते परिचराय अरण्यानां पतये नमो नमो भञ्जते परिमते स्थायुनां पतये नमो नमो कुलिमते पुष्कराण पतये नमो नमः श्रीगाय भोजितागुसभयमुषणां पतये नमो नमो सुनिर्भवतञ्जर्भवसिद्धानां पतये नमो नमो उष्णिगिरे गिरिजराय गुरुज्जानां पतये नमो नमः धर्माय नमो नमः आनन्दानेभ्यः प्रतिदानेभ्यः नमो नमः आयविरोधभ्यः नमो नमो श्रीभ्यो नमो नमः सुरजोदाग्रभ्यः नमो नमः सयानेभ्यः आसीनेभ्यः नमो नमः चित्रबोधाभ्यः नमो नमः सभाभ्यः सभापतिभ्यः नमो नमो श्रीभ्यो समभ्यः नमो नमो आप्याधिभ्यो प्रियन्तेभ्यः नमो नमः गुणाधिपतिभ्यः नमो नमो गणेभ्यो गणपतिभ्यः नमो नमो नादेभ्यो नाथपतिभ्यः नमो नमः